जामातृपुत्रभेदः। रामनगरवासी सीतारामः परोपकारत्वेन अतिथिसत्कारप्रियत्वेन च प्रसिद्धः आसीत्। तस्य गृहम् आगतः कोऽपि अतिथिः याचकः वा कदापि निराशया न प्रतिगच्छति स्म। एकदा सुकामः नाम सङ्गीतविद्वान् कविः तं द्रष्टुम् आगतः। सः धनं प्रसिद्धिं च प्राप्तुम् इच्छन् लक्ष्मणपुरं प्रति गच्छन् आशीर्वादप्राप्तीच्छया सीतारामस्य गृहम् आगतवान् आसीत्। अतिथिसत्कारानन्तरं सीतारामः सुकामम् उक्तवान्, लक्ष्मणपुरे मत्परिचितौ उभौ स्तः। एकः मोहनः, अपरः विशालः। मोहनः मम मित्रस्य परमेशस्य जामाता। सः नगरे सुप्रतिष्ठितः धनिकः, स्वयं कविः अपि सः। कविः कश्चित् अपरस्य कवेः साहाय्यम् अवश्यं कुर्यात् एव। विशालः मम द्वितीयः पुत्रः। सः अपि नगरे प्रसिद्धः एव। परोपकारः तस्य प्रवृत्तिः। सः स्वयं सङ्गीतज्ञः, गायकः च। सः अपि भवतः साहाय्यं कुर्यात् एव। अतः भवान् लक्ष्मणपुरे ताभ्यां मिलतु। भवतः अभीष्टं सिद्धं भविष्यति इति। एतत् श्रुत्वा नितरां सन्तुष्टः सुकामः अवदत्, भवतः आशीर्वादस्य कारणतः लक्ष्मणपुरप्राप्तितः पूर्वम् एव मम कार्यं सिद्धम् इव। इतः गत्वा भवतः नाम उल्लिख्य ताभ्यां सह सम्भाषणं करिष्यामि। भवतः आशीर्वादः मार्गदर्शनं च यदि न अभविष्यत् तर्हि प्रायः मया महत् कष्टम् अनुभोक्तव्यम् अभविष्यत् इति। तदा सीतारामः उक्तवान्, तयोः मेलनावसरे भवता मम नाम न उल्लेखनीयम्। यदि उल्लिख्येत तर्हि भवतः कार्यं खण्डितं भवेत्। तौ साहाय्यं न कुर्याताम्। तौ आत्मानम् असाधारणं भावयतः। कस्यचित् कथनतः मम श्रेष्ठता प्रकाशिता न भवेत् इति तयोः इच्छा। अतः मम नामोल्लेखः भवता न करणीयः एव। तौ तु परोपकारशीलौ एव। अतः साक्षात् दर्शनमात्रेण भवता साहाय्यं प्राप्यते एव इति। लक्ष्मणपुरं प्राप्तवान् सुकामः आदौ मोहनस्य गृहं प्राप्तवान्। अहं कश्चन कविः अस्मि इति आत्मानं परिचाय्य सः उक्तवान्, महोदय, भवतः कलाप्रियतां, कविप्रतिभाम्, उदारतां च श्रुत्वा अहं भवत्समीपम् आगतः। अहम् अपि काव्यक्षेत्रे परिश्रमवान् अस्मि। एतस्मिन् कलापोषके नगरे कलासेवा करणीया इति उद्देशेन अहम् अत्र आगतः अस्मि इति। मोहनः सुकामस्य मेलनात् नितरां सन्तुष्टः। तथापि सः तस्य प्रतिभां परीक्षितुम् इष्टवान्। अतः स्वस्य श्वशुरस्य परमेशस्य जीवनवृत्तान्तं श्रावयित्वा, भवान् एतत् वृत्तान्तं काव्यरूपेण उपस्थापयतु तावत् इति सूचितवान्। सुकामः तत् वृत्तान्तं मनसि निधाय ताललयान्वितं ललितगम्भीरम् एकम् आशुपद्यं रचयित्वा श्रावितवान्। एतत् श्रुत्वा सन्तुष्टः मोहनः, भवान् वस्तुतः श्रेष्ठः कविः इत्यत्र नास्ति सन्देहः। मम मित्रं कलाशेखरः भवादृशस्य कवेः सान्निध्यम् इच्छति। अहं तस्मै एकं पत्रं दास्यामि। तत् स्वीकृत्य भवान् तं पश्यतु। तेन सह विना द्वितीयचिन्तनं भवन्तं स्वीकरिष्यति इति उक्तवान्। एतावत् उक्त्वा कलाशेखराय एकं पत्रं विलिख्य सुकामाय दत्तवान् मोहनः। मोहनस्य अनुज्ञां प्राप्य निर्गतः सुकामः विशालं दृष्ट्वा, अहं कश्चन सङ्गीतज्ञः अस्मि इति वदन् स्वपरिचयम् उक्तवान्।
विशालः सुकामस्य विनयेन व्यवहारेण च नितरां सन्तुष्टः। तथापि सोऽपि सुकामस्य सङ्गीतज्ञानस्य गभीरतां ज्ञातुम् इच्छन् उक्तवान्, मान्यवर, मम पितरम् अधिकृत्य मदग्रजेन एकं पद्यं रचितम् अस्ति। तत् समुचितेन रागेण यदि भवान् श्रावयेत् तर्हि अहम् अनुगृहीतः स्याम् इति। विशालेन दत्तं पद्यं सकृत् पठित्वा समुचितं रागं योजयित्वा सुमधुरेण कण्ठेन गीतवान् सुकामः। विशालः अपि मम मित्रस्य कलाशेखरस्य दर्शनात् भवदिष्टं सेत्स्यति इति उक्त्वा पत्रं दत्त्वा तं प्रेषितवान्। उभयविधम् अपि पत्रं स्वीकृत्य सुकामः कलाशेखरं द्रष्टुं गतवान्। कलाशेखरः स्वयं कविः, कविपोषकः च, सङ्गीतज्ञः, सङ्गीतश्रवणासक्तः च। नगरे धनिकगणे तस्य विशेषमान्यता आसीत् अपि। यः हृदयहारी पद्यं रचयेत्, यश्च विविधैः रागैः मनः तर्पयेत्, तादृशः कश्चन मद्गृहे अस्ति चेत् वरम् इति चिन्तयति स्म सः। सः सुकामेन आनीतं पत्रद्वयं पठित्वा अवदत्, येषु दिनेषु कविमान्याः नीरसश्लोकरचयितारः, सङ्गीतज्ञं मन्याः श्रोतृपीडयितारः च आधिक्येन दृश्यन्ते। अतः वास्तविकाः प्रतिभाशालिनः कलाकाराः विरलाः एव जाताः। एतदर्थम् एव अहं मम मित्राणां पत्रम् अस्वीकृत्य आगतं कमपि न पुरस्करोमि। भवता आनीतयोः पत्रयोः दर्शनात् ज्ञायते यत् भवान् कविः सङ्गीतज्ञश्चापि इति। तथापि प्रत्यक्षं द्रष्टुम् अपि प्रमाणैः दृढीकरणीयं खलु। अतः वदामि, आत्मना रचितम् एकं गीतं सरागं गायतु कृपया इति। एतदनुगुणं सुकामः स्वरचितम् एकं सुन्दरं पद्यं मनोहररागेण गीतवान्। एतस्मात् कलाशेखरः वशीकृतः अभवत्। सुकामविषये न केवलम् आदरः, अपि तु महती मैत्री अपि उत्पन्ना। एवं सुकामस्य जीवनम् अविचिन्तितरूपेण सुखमयं जातम्। एतस्य सर्वस्य कारणं हितचिन्तकाः एव इति सः निर्णीतवान्। अतः हितचिन्तकानां विषये कृतज्ञतां प्रकटयितुं भोजोत्सवः कश्चन व्यवस्थापनीयः इति सः चिन्तितवान्। आदौ सः मोहनस्य समीपं गत्वा उक्तवान्, मान्यवर, भवतः साहाय्येन एव अहं जीवने सुस्थः सफलः च जातः। कृतज्ञताप्रकाशनोद्देशेन अहम् एकं भोजोत्सवं निश्चितवान् अस्मि। तत्र भवता सकुटुम्बम् उपस्थातव्यम् इति मम इच्छा। कृपया एतद्विषये अङ्गीकारः सूचनीयः भवता इति। मोहनाय एषः प्रस्तावः सर्वथा न अरोचत। अतः सः अप्रसन्नतां प्रकटयन् उक्तवान्, भवता स्वयोग्यतायाः प्रतिभायाः च कारणतः एव मम साहाय्यं प्राप्तम्। अत्र मम औदार्यस्य पात्रम् अत्यल्पम्। एतादृशस्य निमित्तं भोजोत्सवस्य व्यवस्थापनं, सर्वेषां पुरतः कृतज्ञताप्रकाशनं च अहं सर्वथा न इच्छामि इति। तदा क्षमायाचनं कुर्वन् विनयेन उक्तवान् सुकामः, इह प्रपञ्चे कृतम् उपकारम् अपि विस्मर्तुम् अर्हः प्राणी मानवः एकः एव। अद्य अहं भवतः महान्तम् उपकारं प्राप्तवान् अस्मि, किन्तु अग्रे भवता कृतम् उपकारं विस्मृत्य भवती अनादरं दर्शयेयं, निन्दनं च कुर्याम्। तदा जनाः मां कृतघ्नं वदन्तः भूत्कुर्युः। तत् न भवेत् इति विचिन्त्य अहं सर्वेषां पुरतः भवता कृतम् उपकारम् अङ्गीकुर्वन् अस्मि। एवम् अङ्गीकारः
अज्ञानजनितातः कृतघ्नतातः रक्षणे वज्रकवचायते। अतः भोजोत्सवस्य विषये अनुरोधं कुर्वन् अस्मि। तद्दिने भवतः उपस्थितिः मम उपकाराय एव इति। मोहनः सुकामस्य बुद्धिमत्तां दूरदर्शितां च दृष्ट्वा सन्तुष्टः सन् उक्तवान्, अस्तु, तस्मिन् दिने उपस्थितः भविष्यामि। तस्य कार्यक्रमस्य निमित्तं मम श्वशुरः परमेशः, श्यालः गणपतिः च निमन्त्रितौ चेत् वरं स्यात् इति। पुनः अपि व्यक्तिद्वयस्य नाम सूचयतु कृपया इति सुकामेन सानुरोधं निवेदितः मोहनः। मम अग्रजं विशालं, पितरं सीतारामं चापि निमन्त्रयितुम् अर्हति भवान् इति सूचितवान्। मोहनः सीतारामवर्यस्य एव पुत्रः, विशालः एतस्य सहोदरः एव इति ज्ञात्वा सुकामः आश्चर्यचकितः अभवत्। यतः सीतारामः विशालम् एव पुत्रत्वेन निर्दिष्टवान् आसीत्, न तु मोहनम्। अनन्तरं सुकामः विशालस्य गृहं गत्वा तमपि भोजोत्सवनिमित्तं निमन्त्रितवान्। सकुटुम्बं सपरिवारं च उपस्थातव्यम् इति तम् अपि सानुरोधं निवेदितवान् सः। तदा विशालः आदौ पितुः सहोदरस्य च नाम सूचितवान्। पुनरपि यदा प्रार्थितं तदा श्वशुरस्य परमेशस्य, श्यालस्य गणपतेः च नाम तेन सूचितम्। एतस्य श्रवणात् सुकामः पुनरपि आश्चर्यचकितः। मोहनविशालौ न केवलं सीतारामस्यैव पुत्रौ, अपि तु तौ परमेशस्य जामातरौ अपि। सीतारामवर्यः एतद्विषये किमपि न उक्तवान् एव। एवं किमर्थं वा स्यात्? प्रत्यक्षदर्शनात् एव एषः अंशः स्पष्टीकृतः भवेत्। सीतारामवर्यः भोजोत्सवार्थं निमन्त्रणीयः अस्ति एव इति चिन्तितवान् सुकामः। रामपुरं प्रति प्रस्थितवान्। सीतारामं दृष्ट्वा साष्टाङ्गं नमस्कृत्य विनयेन उक्तवान् सुकामः, महानुभाव, भवद्विषये मया यत् श्रुतम् आसीत् ततोऽपि नितरां विलक्षणः श्रेष्ठः च अस्ति भवान्। अतः समर्प्यते एषोऽयं प्रमाणाञ्जलिः। भवतः परोपकारबुद्धिं निस्वार्थभावनां च दृष्ट्वा यथा आकृष्टः अस्मि, तथैव भवतः रहस्यमयबुद्धिं गम्भीरज्ञानं च दृष्ट्वा आश्चर्यचकितः अपि अस्मि। भवतः सूचनायाः अनुगुणम् अहं भवन्मित्रस्य परमेशस्य जामातरं मोहनं, भवतः द्वितीयपुत्रं विशालं च दृष्टवान्। तयोः साहाय्यस्य कारणतः, भवतः आशीर्वादस्य कारणतः च अहं जीवने सुस्थितिं प्राप्तवान् अस्मि। साहित्यसङ्गीतयोः सेवां कर्तुम् उत्तमम् अवकाशं प्राप्तवान् अस्मि अपि। भवतां सर्वेषां सहकारेण एव अहम् एतां स्थितिं प्राप्तवान् इत्यत्र नास्ति सन्देहः। उपकृतवतां विषये कृतज्ञताप्रकाशनं मम धर्मः। अतः एकं भोजोत्सवं निश्चितवान् अस्मि। तदर्थं निमन्त्रयितुम् अत्र उपस्थितः अस्मि। एतदवसरे एतत् अपि ज्ञातुम् इच्छामि यत् मोहनविशालौ भवतः पुत्रौ एव चेदपि, परमेशस्यैव जामात्रौ चेदपि, एकं स्वपुत्रत्वेन अपरं च परमेशजामातृत्वेन च भवान् किमर्थं निर्दिष्टवान् इति। अल्पमतिः अहम् एतस्य रहस्यं ज्ञातुं नाशक्तवान् इति। तदा सीतारामः मन्दहासपूर्वकम् उक्तवान्, यद्यपि मोहनः विशालः च समर्थौ, सम्पन्नौ, सम्मान्यौ, परोपकारशीलौ च स्तः, आतिथ्यादिषु वंशपरम्परायाः एव अनुसर्तारौ सः, तथापि मोहनस्य स्वाभाविकः पक्षपातः श्वशुरस्य विषये, विशालस्य तु मद्विषये। मोहनः स्वशुरपरिवारस्य प्राधान्यं चिन्तयति, विशालश्च मत्परिवारस्य।
यथा बुद्धस्य अनुयायिनः बौद्धाः, शिवस्य अनुयायिनः शैवाः, भगवती भक्तिमान् भक्तः, गुरोः आज्ञाकारी शिष्यः, तथैव श्वशुरस्य महत्त्वं यः चिन्तयति सः जामाता इति। पितुः महत्त्वं यः चिन्तयति सः पुत्रः इति च उच्यते। व्यक्तीनाम् आचरणं, व्यवहारं, चिन्तनं च अवलम्ब्य एतादृशानां शब्दानां प्रयोगः भवति। एषः अंशः भवतः विषये अपि अन्वितः भवति। यदि भवान् कलाशेखरस्य इच्छानिच्छादिमात्रम् अनुसरन् तस्य आश्रयमात्रम् एव अवलम्बमानः तिष्ठेत् तर्हि भवान् तस्य सेवकमात्रं भवेत्। भवता तु महाकविना सङ्गीतकुलतिलकेन च भवितव्यम्। अतः विस्तृतः कविप्रपञ्चः सङ्गीतसागरः च भवता कदापि न विस्मर्तव्यः इति। सीतारामस्य उपदेशः विचारचातुरी च सुकुमारस्य हृदयं प्राविशत्। जीवनस्य लक्ष्यं स्फुटं जातम्, मार्गश्च स्पष्टः जातः। मोहनः आदौ श्वशुरश्यालयोः नाम्नः उल्लेखं कृत्वा अनन्तरकाले पिता भ्रात्रोः नामलेखं कृतवान्। अतः तस्य जीवने जामातृत्वं प्रधानं जातम्, पुत्रत्वं च गौणम्। किन्तु विशालः तावत् आदौ पिताभ्रात्रोः नाम्नः उल्लेखं कृतवान्, अनन्तरम् एव श्वशुरश्यालयोः नाम उल्लेखितवान्। अतः तस्य जीवने पुत्रत्वं प्राथम्यम् आवहति, जामातृत्वं च द्वितीयस्थाने तिष्ठति इति चिन्तितवान् सुकामः। एवं जामातृपुत्रभेदं ज्ञातवान् सुकामः सर्वदा ज्ञानपूर्णम् एव वचनं वदन्तं सीतारामम् आदरेण भोजोत्सवार्यं निमन्त्र्य तदीयाम् अनुज्ञां प्राप्य ततः निर्गतवान्। कथा समाप्ता।